अस्याम ईपीजी पाठशालायाम भवताम स्वागतम। मम नाम डॉक्टर देवेंद्र प्रसाद मिश्रा। अहम श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठस्य वेद विभागे सहायकाचार्योस्मि। अस्मिन् पाठे भवन्तः अथर्ववेद संहितायाः ऐतिहासिकं वर्णनं तत्रोपवर्णितानां ऐहिक आमुष्मिक लौकिक पारलौकिक फल प्रदात्रीणां विषयाणां च अध्ययनं करिष्यन्ति। अत्र बहुविधानां आध्यात्मिक आदि भौतिक आदि दैविकानां लोकोपकारी विषयाणां समाज परिवार राष्ट्र विश्व रक्षार्थं विहितानां अनेक विध उपायानां च चर्चा वर्तते। विदन्ति धर्मार्थ काम मोक्षान एभिरिति वेदाः। तत्र कोऽसौ वेद इति प्रथमं निरूप्यते। विद्धातोः घञ् प्रत्ययेन वेद शब्दो निष्पद्यते। विद्ज्ञाने विद्विचारणे विद्लाभे विद्सत्तायाम् इत्यादि धातुभ्यो निष्पाद्यते। मंत्र ब्राह्मणात्मको वेदः प्रथमं चतुर्धा विभक्तः। ऋग्वेदो यजुर्वेदः सामवेदो अथर्वेद इति। तत्र छन्दोबद्धा मन्त्राः ऋक् उच्यन्ते। छन्दोहीना गद्यात्मकाः अर्थवशेन विभज्यमाना मन्त्राः यजुष्पदवाच्याः। ऋक्षुगीयमानो गान विशेषः सामपदाविधेयः। छन्दोबद्धा ऋग्विशेषा एव अथर्वाङ्गिरस इत्युच्यन्ते। एवं चतुर्धा विभक्त वेद राश्यांतर्गता ऋग्वेदादयोपि बहुशाखा भिन्नाः। तत्र एकशत मध्वर्यु शाखाः सहस्रवर्त्मा सामवेद एकविंशतिधा बाह्वृच्यं नवधा अथर्वणो वेदः इति महाभाष्यकारो ब्रवीति। वेद संहितानां मध्ये अथर्ववेद संहिता स्ववर्ण विषय विशिष्टतामूलकं किमपि वैलक्षण्यं भजत इति परिचितं वेदाध्यायिनां विपश्चिताम्। शान्तिक पौष्टिकाभिचारिक अद्भुतानि कर्माणि संहिता विधावुक्तानि ततश्च अयमथर्वा शान्तेः पुष्टेः शत्रूणां मुच्छेदादेश्च विषय मुपवर्णयति। सायणाचार्योप्यथर्वव्याख्यायां पौरोहित्यं शान्तिक पौष्टिकानि राज्ञामथर्ववेदेन कार्येत ब्रह्मत्वञ्च इत्युल्लिख्य विष्णुपुराणोक्तम् उद्धरति। शान्तिपुष्ट्यभिचारार्था एक ब्रह्मर्त्विगाश्रयाः क्रियन्ते अथर्ववेदेन त्रयेवात्मीयगोचराः। इत्थं नृपाणामथर्ववेदायत्तानि निखिलं पौरोहित्यं शान्तिकर्माणि पुष्टिकर्माणि च। यज्ञीयब्राह्मणोऽपि सर्वो विधिः अथर्वदिशा विधेयः। तत्र ग्रन्थात्मके वेद शब्दे शब्द ज्ञान साधनत्वमेव प्रायेण विद्वांसः समन्वयन्ति। अन्वेषण प्रक्रियया परिशील्यमाने तु सर्व विध ज्ञान साधनत्वं ज्ञान रूपत्वं सत्ता साधनत्वं सत्ता रूपत्वं स्थिति साधनत्वं स्थिति रूपत्वं चेत्यादि वेद शब्दार्थे समन्वितं भवति। यद्यपि प्रकरणत एव तु मन्त्राः निर्वक्तव्याः नैक पदानि निर्भूयाद् इत्यादि यास्केन शब्दार्थ निर्धारणं तथैव क्रियते। अथ सर्वे सर्वार्थवाचकाः इति कामदोग्धृत्वात् शब्दानां व्याकरणकोशादिबलाच्चानेके विलक्षणाश्च वेद शब्दार्थाः सम्भवन्ति। तथापि योगाद् रूढिर्वलीयसि इति न्यायेन योगरूढार्थ एव ग्राह्यो भवति। विनोदाय गृह्यतां यथायथ मन्येत्यर्थाः परन्तु प्राकरणिकोऽर्थाः सदैवाङ्गीकर्तव्याः। यथा एक एव वेद शब्दः स्वरभेदात् भिन्नार्थो माधति। तत्राद्युदात्तः वेद शब्दः शब्दराशिर्बोधकः ग्रंथवाच्यकः। अपरस्तु अन्त्योदात्तः कुसमुष्टेर्बोधकः वेदं कृत्वा वेदिं करोति इति श्रौतवचनात्।
वेद शब्द विधेयस्य कुसमुष्टेर बंधानंतरम दर्श पूर्णमास वेद निर्वाणम करोत्तद्वर्युः तत्र वेद विमोके मंत्रः वेदोस्येन त्वं देव वेद देवेभ्यो वेदो भवस्तेन मह्यं वेदो भूयाः। अर्थात हे कुश मुष्टि निर्मित पदार्थः त्वं वेदोसि ज्ञान स्वरूपोसि हे देव यस्मात् त्वं देवानां ज्ञापको भूः तस्मात् त्वं मम यज्ञानुष्ठानस्यापि देवेभ्यो ज्ञापको भव। यागम ज्ञापकेत्यर्थः अमुमेवार्थम आधारीकृत्य पाणिनीरपि प्रकरणद्वये उच्छादिगणे ऋष्यादिगणे च वेदशब्दः पठितः। अतएव मंत्र ब्राह्मणात्मक शब्दरासारेव मुख्यो वेदशब्दः स एवारि जातेः सर्वस्वम् तन्मूलिकैव भारतीया संस्कृतिः तमेवाधारीकृत्य ज्ञान विज्ञानादि कर्माणि साधयितुं महतां प्रयत्नः। मंत्र ब्राह्मणात्मको वेदः प्रथमं चतुर्धा विभक्तः ऋग्वेदो यजुर्वेदः सामवेदो अथर्ववेद इति। तत्र छन्दोबद्धा मन्त्राः ऋक् उच्यन्ते छन्दोहीना गद्यात्मकाः अर्थवशेन विभज्यमाना मन्त्राः यजुष्पदवाच्याः। ऋक्षु गीयमानो गान विशेषः सामपदविधेयः छन्दोबद्धा ऋग्विशेषा एव अथर्वाङ्गिरसित्युच्यन्ते। एवं चतुर्धा विभक्त वेदराश्यन्तर्गता ऋग्वेदादयोपि बहुशाखा भिन्नाः तत्र एकशतमध्वर्युशाखाः सहस्रवर्त्मा सामवेद एकविंशतिधा बाह्वृच्यम् नवधा अथर्वणो वेदः इति महाभाष्यकारो ब्रवीति। अथर्वेदस्य महत्त्वम् वेदसंहितानां मध्ये अथर्वेदसंहिता स्ववर्ण विषय विशिष्टतामूलकं किमपि वैलक्षण्यं भजत इति परिचितं वेदाध्यायिनां विपश्चिताम्। सांतिक पौष्टिका विचारिका भूतानि कर्माणि संहिता विधावुक्तानि सायणाचार्योपि अथर्व वेद व्याख्यायां पौरोहित्यं सांतिक पौष्टिकानि राज्ञामथर्ववेदेन कार्येत ब्रह्मत्वञ्च इत्युल्लिख्य विष्णुपुराणोक्तमुद्धरति। शान्तिपुष्ट्यविचारार्था एक ब्रह्मर्त्विगाश्रयाः क्रियन्ते अथर्ववेदेन त्रय्येवात्मीयगोचराः। इत्थं नृपाणाम् अथर्ववेदायत्तानि निखिलं पौरोहित्यं शान्तिकर्माणि पुष्टिकर्माणि च यज्ञीय ब्राह्मणोऽपि सर्वो विधिरथर्वोक्ता दिशा विधेयः। अथर्वणो वेदत्वे अंगीकृते गोपत ब्राह्मणेन वैतान सूत्रेण चास्याथर्वणः संबंधो वैदिकैर् विधिभिः संस्कारैश्च संस्थापयितुमुक्तम्। यद्वेदोऽयं पुरोहितस्य ब्राह्मणस्तथा तत्सम्बन्धिकर्तव्यञ्चोपदिशति। शान्तिपुष्टिक्रियायाः प्राधान्येन प्रतिपादको अथर्ववेदः अथर्वनामकेन ऋषिना दृष्टत्वात् अथर्ववेद इत्युच्यते। अथर्ववेदे विंशतिकाण्डानि एकत्रिंशत्तधिकसप्तशतकानि सूक्तानि सप्ताशीत्युत्तरनवशताधिकपञ्चसहस्रमन्त्राः विद्यन्ते। वेदेषु अथर्ववेदे बहुविशिष्टता निदधाति। अथर्ववेद आमुष्मिकम् ऐहिकं फलं च प्रयच्छति। जीवने पुरुषार्थ चतुष्टयस्य प्राप्त्यर्थमिह वेदे विविधानामनुष्ठानानां विधानं विहितमस्ति। ऐहिक आमुष्मिक लौकिक पारलौकिक विषयाणां प्रतिपादकत्वेनाथर्ववेदः वैदिकसंहितायां स्वाभ्यर्हितत्वं स्थापयति। ब्रह्मा नामको यः ऋत्विक् यज्ञस्याध्यक्षो भवति तस्य ब्राह्मणः प्रधानवेद अथर्ववेद एव भवति। अथर्वेदस्योपलब्धेष्वनेकाविधानेषु अथर्ववेद ब्रह्मवेद अङ्गिरोवेद अथर्वाङ्गिरस्वेदादिनामानि प्रमुखानि सन्ति। थर्वधातुः कौटिल्यार्थस्तथा हिंसावाचको अस्ति। अत एवाथर्वशब्दस्यार्थो भवति अकुटिलतावृत्त्या अहिंसावृत्त्या च मनसः स्थैर्यप्राप्तकर्ता साधकः। होत्रिवेदादिनाम्नः तुलनयामुपरि ब्रह्मकर्मणः प्रतिपादकत्वेनाथर्ववेदः ब्रह्मवेदः कथ्यते। अथर्ववेदोऽयम् अथर्वाङ्गिरस ऋषिद्वयेन दृष्टानां मन्त्राणां
समूहं प्रस्तौति। अथर्वदृष्टमन्त्राः शान्तिपुष्टिकर्म युक्ताः सन्ति, तथा अङ्गिरसदृष्टमन्त्रास्तु अभिचारिकाः सन्ति। प्रत्यङ्गिरसयोगस्य तात्पर्यमभिचारस्य प्रतिविधानमस्ति। शान्तिपौष्टिककर्माविधानेन तथा आभिचारिककर्माविधानेन स्पष्टो भवति यद् अथर्ववेदे द्विविधाः मन्त्राः सङ्गृहीताः सन्ति। मारण मोहन उच्चाटनादि प्रख्यात कर्मणां विधानं अंगिरस कल्पे दर्शितम्। एवं नारदी पुराणे व्यासस्य वचनमस्ति, तत्र चांगिरसे कल्पे सत्कर्माणि सविस्तरम्, अविचार विधानेन निर्दिष्टानि स्वयंभुवा। अथर्वणशाखाभेदाः। अथर्ववेदस्य मतांतरेण पृथक पृथक शाखाभेदाः दृश्यन्ते। मुक्तिकोपनिषत् यथा अथर्वणस्य शाखा स्युः पञ्चाशत् भेदतो हरेः, अर्थात् अथर्ववेदस्य पञ्चाशत् शाखाभेदाः सन्ति। मतांतरेण नवधा अथर्वणो वेदः, ताः इमाः पैप्लादा स्तौदा मौदा सौनकीया जाजलिया जलदा ब्रह्म वदा देवदर्शश्चारण वैद्याश्चेति। इत्यनेन वेदस्यास्य नवशाखा आसन्। परं सम्प्रति अथर्ववेदस्य संहिता द्वयमेव उपलभ्यते, पैप्लाद संहिता सौनक संहिता चेति। सौनक संहितायां मुद्रितायां विंशतिः काण्डानि, एकत्रिंशत् अधिक सप्तशतं सूक्तानि, सप्ताशीत्युत्तर नवशताधिक पञ्चसहस्रमन्त्राश्च सन्ति। प्रचलिता अथर्वसंहिता सौनक शाखान्तर्गता, पैप्लाद शाखा संहितापि अनतिचिरेणैव मुद्रिता। ब्राह्मणं तु एकमेव गोपथाविधोमुपलभ्यते। अथर्ववेदस्य गोपद्ब्राह्मणे एकादश प्रपाठकाः सन्ति। अथर्ववेदस्य उपनिषद् सौनकीयाया शाखायाः मुण्डकोपनिषत् माण्डूक्योपनिषच्च तथा पैप्पलाद शाखायाः प्रश्नोपनिषत् लभ्यते। अथर्ववेदस्याङ्गाद्युपग्रन्थाः। संहिता ब्राह्मणयोरनुसारेणैव सप्रयोगश्रौतस्मार्तधर्मकर्मणां निर्देशकाः श्रोतृग्रन्थाः भवन्ति। गोपतब्राह्मणानुसारेण पञ्चभिः सूत्रैर्विनियोगो अभितः। कौशिकं वैतानं नक्षत्रकल्पः आङ्गिरसकल्पः शान्तिकल्पश्चेति तदुक्तमुपवर्षाचार्यैः कल्पसूत्राधिकरणे। नक्षत्रकल्पो वैतानस्तृतीयः संहिताविधिः, तुर्य आङ्गिरसः कल्पः शान्तिकल्पस्तु पञ्चमः। साकल्येन संहितामन्त्राणां शान्तिकपौष्टिकादिषु कर्मसु विनियोगविधानात् संहिताविधिर्नाम कौशिकं सूत्रम्। इदं गृहसूत्रं कथितुं शक्यते, एवमेव वैतानश्रौतसूत्रमवगन्तव्यम्। वृत्तिप्रकरणादिविषयाः शिक्षाग्रन्थे सन्ति। शङ्कुप्रमाणतच्छायातो मुहूर्तमानादिकं ज्योतिषे वर्तते। अक्षरप्रमाणद्वारा पादनिर्णयस्तद्द्वारा छन्दो निर्णयः। वैदिकपारिभाषकशब्दानां सङ्कलनं निघण्टुग्रन्थे वर्तते। चतुरध्यायिका ग्रन्थे कौशिक व्याकरण सूत्राणि सन्ति। स्वर संधि विकृति नियम सूत्राणि च अथर्व प्रातिसाक्ष्ये ग्रन्थे सन्ति। एतदतिरिक्त उपवेदाः पंच पटलिका दन्त्योष्ठ विधिः बृहत् सर्वानुक्रमणिका विनियोग माला कौशिक सूत्र पद्धतिः संगीत कलादयाः ग्रन्थाश्च उपलभ्यन्ते। अथर्वण परिचयः। पुराणेषु ब्राह्मणो मानसपुत्राणां विवाह वंश विस्तारादि प्रकरणे अथर्वणो वर्णनं श्रीमद्भागवत महापुराणे प्राप्यते। यथा अथर्वणे अददाच्छान्तिं यथा यज्ञो वितन्यते, यज्ञ विस्तारको अथर्वा शान्तायाः पतिरुक्तः, तथैव चित्तिस्वथर्वणः पत्नी लेभे पुत्रं धृतव्रतम्। धर्मराज युधिष्ठिरस्य यज्ञे समागतेषु ऋत्विच्छु अथर्वाप्यासीत्। मुण्डक उपनिषद
अनुसारेण अथर्वणस्य पितुः संकेतो अस्पष्टतः लभ्यते। यथा ब्रह्मा देवानां प्रथमः संबभूव, विश्वस्य कर्ता भुवनस्य गुप्ता, स ब्रह्म विद्यां सर्वविद्या प्रतिष्ठा अथर्वणे ज्येष्ठपुत्राय प्राह, अथर्वणेयां प्रवदेत ब्रह्माद्यथर्वा तां पुरोवाचाङ्गिरं ब्रह्म विद्यां, स भारद्वाजाय सत्यवहाय प्राह, भारद्वाजोऽङ्गिरसे परावराम्। इत्यनेन स्पष्टो ध्वन्यते यदथर्वा ब्रह्मणो मरीच्यादीनाम् आद्यानां मानसपुत्राणां श्रेष्ठः ज्येष्ठः विशिष्टश्चासीत्। वरुणाथर्वणो संवादो अथर्वेदे संपत्कर्मनामि सूक्ते प्रश्नोत्तर पद्धत्या लभ्यते। यत्र अथर्वणो यथार्थस्वरूपं व्यज्यते, संपत्कर्म सूक्तस्य व्यावहारिकं पक्षमवलोक्य विज्ञायते यदिदं सूक्तं सामाजिकं पक्षं दृढयति। अथर्वेदस्य प्रमुखानि सूक्तानि। अथर्वेदे वर्णितानां सूक्तविषयाणां विभाजनं त्रिधा कर्तुं शक्यते, आध्यात्मिकम्, आधिभूतम्, आधिदैवतं चेति। अध्यात्मप्रकरणे ब्रह्मजीवविषयकं परमात्मविषयकं प्रतिपादनं चास्ति। आधिभूतप्रकरणे राजा राज्यशासन संग्राम शत्रुवाहनादीनां च वर्णनम् अस्ति। आदिदैवत प्रकरणे विभिन्न देवतानां विविधानां यज्ञानां कालादीनां च विषये ज्ञातव्य विषयाणां वर्णनम् अस्ति। तद्यथा भैषज्ज सूक्तम्। भैषज्जस्य सूक्त प्रकरणे रोगाणां चिकित्सा संबंधिनां मंत्राणां तथा विधि विशेषाणांतर्भावो भवति। आयुष्य सूक्तानि। आयुष्य सूक्त विभागे दीर्घायुषे बहुविधा प्रार्थना परक मंत्राः सन्ति। पौष्टिकानि। पौष्टिक सूक्त विभागस्य अंतर्गते गृह निर्माणाय, शीरकर्षणाय, बीज वपनाय, अन्नोत्पादनाय, व्यापार हेतवे विदेश गमनाय, नानाविधा आशीर्वादाय च प्रार्थना कृतास्ति। अविचार कर्मणि। अविचारांतर्गतेषु सूक्तेषु शत्रुबाधा निवारणम्, असुर विनाशनम्, मारण मोहन उच्चाटन वशीकरण विद्वेषण स्तंभादीनां प्रयोगा सन्ति। सौमनस्यानि। येषु सूक्तेषु पारिवारिक सामाजिक राजनैतिक जीवने सामंजस्यं स्थापनाय वर्णनं कृतं वर्तते। याज्ञिकानि। अस्मिन् प्रकरणे याज्ञिक परंपरायाः साक्षात् विधानानि उपस्थापितानि सूक्तानि वर्तन्ते। सृष्टि विषयकानि ब्रह्म संबंधीनि च। अस्मिन् प्रकरणे सृष्टि तत्त्वस्य विवेचकानि आध्यात्मिकानि सूक्तानि संगृहीतानि सन्ति। प्रायश्चित्तानि। प्रायश्चित्त सूक्तेष्वेषु प्रायश्चित्तस्य विधानम् उपलब्धमस्ति। राजकर्माणि। राजकर्म विभागे राजभिः संबद्धानि बहूनि सूक्तानि समुपलब्धानि सन्ति। एवमेव राजराष्ट्रशासनं संग्रामादिकं शत्रुनाशनं मणिधारणं पापादिनाशनं अन्नादिकं सुखसम्पत्प्राप्तिः खिलानि कालः पश्वादिकम् इत्येवमादीनि जनानां मैहिका मुस्मिक फलप्राप्ति साधकानि सूक्तानि सन्ति वेदेस्मिन्। अथर्व प्रोक्तानि कर्माणि। अथर्ववेदस्याः सौनिकीय संहिताया गोपत ब्राह्मणे कौशिक वैतान्नाक्षत्र आंगिरस शांतिक कल्पानुसारेणानुवाक सूक्त मंत्राणां विनियोगो विभिन्नेषु शांतिकेषु पौष्टिकेषु च कर्मसु दृश्यते। तथा मेधा जननम्, अध्यात्मम्, ब्रह्मचर्य संपादनम्, ग्राम नगर दुर्ग राष्ट्राणां शत्रुतो अभिरक्षणम्, पशु पुत्र धन धान्य प्रजा करि तुरगादि संपत् साधनम्, प्रजा ना मैक मत्य संपादकम्, राजकर्म संग्राम जय साधकम्, शत्रु सेना सम्मोहनोद्वेजन स्तंभनोच्चाटनादिकम्, स्वसेनोत्साह
अभय रक्षणम युद्धे जय पराजय ज्ञानम सेनापत्यादि विजय साधनम नवशाला निर्माणम विविध भैषज्य निर्माणम कृमिनाशनम विवाह गर्भाधानादि सौभाग्य संवर्धनम वाणिज्य लाभ संपादनम स्वस्त्ययनम इत्येवमादीनि जनानां मैहिका मुस्मिक फल प्राप्ति साधकानि बहूनि कर्माणि वेदेस्मिन् प्रोक्तानि सन्ति। अथर्वेद भाष्यम् अथर्वेदे न केवलं ज्वरादि व्याधीनाम अपितु सर्वेषामाधीनाम अपि निवारणोपाय दर्शनात् यत् वेदो अयम् अशेषस्य मानुषजातस्य परमोपकारकत्वेन वरीवर्ति। आचार्य सायणात् पूर्ववर्ती अथर्व संहितायाः न कोऽपि भाष्यं मिलति। आचार्य सायणः संपूर्णायाम् अथर्व संहितायाम् उपरि भाष्यं लिलेख। संहिता भाष्ये अथर्ववेद भाष्यस्य रचना सर्वान्ते अभवत्। अथर्व भाष्योपोद्घाते सायणाचार्येण लिखितं पारलौकिक फलदायकं वेद त्रितयं प्रथमं व्याख्याय तत्पश्चात् लोक कल्याण प्रदम अथर्ववेदस्य भाष्यम लिखितम। व्याख्याय वेद त्रितयम् आमुस्मिक फल प्रदम ऐहिका मुस्मिक फलम चतुर्थम व्याचिकीर्षति। अथर्ववेद भाष्यकाराः वेदस्य भाष्यकारेषु सायणाचार्यस्य स्थानम सर्वोपरि वर्तते। आचार्य चरण सायणो विजयनगर संस्थापक राजाधिराज बुक्कस्य महाराज हरिहरस्य च अमात्य आसीत। आचार्य सायणो वैदिक संप्रदायस्य यथार्थया तत्ववेत्ता आसीत। तदीयं वेदभाष्यं वेदार्थोन्मीलनकारिषु भाष्येषु श्रेष्ठतरं भाष्यमस्ति। सौनिकीयाथर्ववेदस्य सायणाचार्यात् पूर्ववर्ती न कोऽपि भाष्यकारो अभवत्। आचार्य माधवः सायणाचार्यस्य अग्रजः निजज्येष्ठभ्रात्रा माधवाचार्येण प्रेरितो भूत्वा वेदव्याख्याकार्येऽस्मिन् असौ प्रवृत्तो अभूत्। अस्य जन्म भारद्वाजगोत्रस्य दक्षिणात्यस्य श्रीमतः मायणस्य गृहे पुत्ररूपेण अभूत्। अस्य मातृनाम श्रीमायी तथा लघुभ्रातरस्य नाम भोगनाथश्चासीत। सायणाचार्यस्य त्रयो गुरवः आसन् विद्यातीर्थः श्रीकण्ठः भारतीतीर्थश्च। सायणाचार्येण सम्पूर्ण सौनकीय अथर्वेदसंहितायामुपरि स्वभाष्य मलेखि कार्यमिदमेतावन् महत्वपूर्णमभवत् यस्य समत्वं न केनापि प्राचीनाचार्येण सह भवितुं शक्यते नापि केनापि परवर्तिना आचार्येण सहैव। नृपाज्ञया सायणाचार्यो अनेक वैदिक ग्रन्थेषु टीकां भाष्यं च कृतवान्। वेदेषु स्वराणां महत्वं वेदपाठ परिरक्षणं स्वराणां प्रथमं प्रयोजनमस्ति। द्वितीयं प्रयोजनम् इदं यत् तैस्तत्तत् पदगतो अर्थो निर्धार्यते यथा चाह गो नर्दियः। याज्ञिकाः पठन्ति स्थूल पृखति माग्निवारुणी मनड्वा हि मालभेत इत्यत्र संदेहः। स्थूल चासौ पृषति च स्थूल पृषति इत्येष विग्रहो अत्र गाह्यो वा स्थूलानि पृषन्ति यस्याः सा इति। एवं विधायाः शङ्कायाः निवृत्तिः स्वरेणैव भवितुं शक्यास्ति। वाक्य निर्णय नार्थमपि स्वराणामपेक्षा भवति। उदात्तः अनुदात्तः स्वरितश्चेति वैदिकाः स्वराः सामान्यतः भवन्ति। तदुक्तं पाणिनीयशिक्षायाम् उदात्तश्चानुदात्तश्च स्वरितश्च स्वरात्मयः। जात्याभिनिहितादिभेदेन अन्येऽपि स्वरभेदाः क्वचित् शिक्षादिषु प्रतिपादिताः परन्तु तेषाम् उदात्तानुदात्त स्वरितस्वरमेवान्तर्भावमस्ति। एतेषाम् उदात्तादीनां त्रयाणां स्वराणां लक्षणानि व्याकरणे प्रातिशाख्येषु च लभ्यन्ते। तथा हि आचार्यः पाणिनि उदात्तादीनां स्वराणां लक्षणानि इत्थं निर्दशति।
उच्चैरुदात्तः नीचैरनुदात्तः समाहारस्वरितः एतत् समानार्थकान्येव शब्दतोपि प्रायेण समानानि उदात्तादि स्वरूपनिरूपकानि सूत्राणि प्रातिशाख्योऽपि लभ्यन्ते। उदात्तोच्चारणे जायमानयोः गात्रनिग्रह स्वररोक्षयोः अनुदात्तोच्चारणे जायमानयोः गात्रशैथिल्यस्य स्निग्धित्वयोश्च हेतुरपि दर्शितः। तथा हि एतदनुसारेण प्रयत्नस्य तीव्रत्वं गात्रनिग्रहे वायोः तीव्रगतित्वञ्च स्वरस्य रोक्षे हेतुः। एवं प्रयत्नस्य मान्द्यं गात्राणां शैथिल्ये वायोर्मन्दगतित्वं स्वरस्य स्निग्धत्वे हेतुः। उदात्तोच्चारणे प्रयत्नः तीव्रो भवति, तेन गात्राणां निग्रहः, तेन च कण्ठस्य संवृत्तता भवति। तदानीं वायोः तीव्रगतित्वात् स्वरस्य रुक्षता भवति। अनुदात्तोच्चारणे प्रयत्नः मन्दो भवति, तेन गात्राणां शैथिल्यं, तेन च कण्ठस्य विवृतता भवति। तदानीं वायोर् मन्द गतित्वात् स्वरस्य स्निग्धता भवति। याज्ञवल्क शिक्षायामपि उदात्तादयः त्रयः स्वराः निर्दिष्टाः, यथा उदात्तश्चानुदात्तश्च स्वरितश्च तथैव तत् लक्षणं वर्णयिष्यामि दैवितं स्थानमेव च शुक्लमुच्चं बीजानीयान्नीचं लोहितमेव च श्यामन्तु स्वरितं विद्याद्दग्निमुच्चस्य दैवतम्। नीचे सोमं बीजानीयात् स्वरिते सविता भवेत्, उदात्तं ब्राह्मणं विद्याद्नीचं क्षत्रियमेव च वैश्यस्तु स्वरितं विद्याद् भारद्वाजमुदात्तकं नीचं गौतमित्याहुर्गार्ग्यं च स्वरितं विदुः। विद्यादुदात्तं गायत्रं नीचं त्रैष्टुभमेव च जागतं स्वरितं विद्यादेवमेवं नियोगतः। गान्धर्ववेदे ये प्रोक्ताः सप्त षड्जादयः स्वराः तयैव वेदे विज्ञेयास्त्रय उच्चादयः स्वराः। उच्चौ नीषाद गान्धारौ नीचा वृषभ धैवतौ शेषास्तु स्वरिता गेयाः षड्ज मध्यम पञ्चमाः। शैश्रीय शिक्षायामपि उदात्तानुदात्त स्वरित प्रचयाः चत्वारः स्वरभेदाः निर्दिष्टाः। अत्र शिक्षायाम् एतेषां चतुर्णामपि लक्षणान्यपि निर्दिष्टानि सन्ति, यथा नीचस्वरोऽनुदात्तः स्यादुच्चोदात्त उच्यते, स्वरितं तत्समाहारस्तदैक्यं प्रचयः स्मृतः। कौटिलीय शिक्षायामपि उदात्तानुदात्तस्वरितश्च भेदेन चत्वारः स्वराः तेषां लक्षणानि च निर्दिष्टानि। प्रचयस्य उदात्तसदृशश्रुतित्वमपि अत्र वर्णितमस्ति। प्रापञ्चिकवाङ्मये वेदानाम् अस्थानम् असाधारणं विराजत इत्यत्र न कस्यापि अस्ति विप्रतिपत्तिः। अथर्ववेदे तावत् आध्यात्मिका आधिभौतिका आधिदैविकाश्च विषया समुपलभ्यन्ते। आत्मानात्म परमात्म सम्बद्धा आध्यात्मिकाः, भूगोल खगोलादि सम्बद्धा आधिभौतिकाः, हौत्र अध्वर्य उद्गात्र ब्राह्म सम्बद्धा यज्ञयागादयः तत्तद्देवोपासना सम्बद्धाश्च विषया आधिदैविकाः सन्ति। त्रय्यामनुक्तानाम् अवशिष्टानाम् ऋगादित्रयाणां सारभूतः सरसश्चायम् अथर्वेदो वर्तते। अत एवायं वेदेषु चूडामणिश्चतुर्षु वेदेषु ब्रह्मेति पदं चालभत। अथर्वसंहितायां तत्तत् उपनिषत्सु ब्रह्मरूपिण्याः परम सम्पन्नायाश्च विराजो वाग्देव्याश्च जाज्वल्यमानं महत्त्वं दृश्यते। सौनकी अथर्वेद संहितायां विंशतिः काण्डानि एकत्रिंशदधिक सप्तशतकानि सूक्तानि, सप्ताशीति उत्तर नवशताधिक पञ्चसहस्र मन्त्राः सन्ति। अस्याः सौनकीयाथर्ववेद संहिताया गोपथ ब्राह्मणे
कौशिक वैतान कल्पानुसारेण अनुवाक सूक्त मंत्राणां विनियोगो शांतिकेषु पौष्टिकेषु च कर्मसु दृश्यते। यद्यपि सर्वसाधारणं मतं वर्तते यत् किञ्चिदपि भूतं भविष्यच्च वर्तते तत्सर्वं वेदान्तर्गतमेव नास्ति तत् व्यतिरिक्तं किमपि। अथर्वेदस्येतिहासः परिचयश्चेति विषयमवलम्ब्य अथर्ववेदस्य महत्त्वम् अथर्ववेदस्य अंगाद्युपग्रन्थाः अथर्वण परिचयश्चेत्यादीनां विषयाणां संक्षिप्त रूपेण वेदमूलको विमर्शः मया अत्रो लिखितः। धन्यवादः।